सदा स्मेरवक्त्रं कृपापूर्णनेत्रं स्थिरं दीनमित्रं जनप्रीतिपात्रं सुविज्ञातशास्त्रं कषायाक्तवस्त्रं दयानन्दरूपं मदाचार्यमीडे परब्रह्मनिष्ठं स्वधर्मनिष्ठम् अहिंसैकनिष्ठं स्वशिष्यसुजुष्टं यतीनां गुरूणां दयानन्दरूपं मदाचार्यमीडे सुशास्त्रे चरन्तं सदा सञ्चरन्तं जनान् बोधयन्तं भवादुद्धरन्तं मठां स्थापयन्तं गुरून् पूजयन्तं दयानन्दरूपं मदाचार्यमीडे कलानां प्रचारं ददानं विनम्रं स्वयं ग्रन्थकारं सतां मानितारं नमतापहारं स्वयं निर्विकारं दयानन्दरूपं मदाचार्यमीडे सदा शान्तमूर्तिं सदा क्षान्तिमूर्तिं सदा दान्तिमूर्तिं सदा सत्यमूर्तिं प्रमाणप्रवृत्तिं दिशन्तं सुकीर्तिं दयानन्दरूपं मदाचार्यमीडे इदं पञ्चकं यः पठेत् शुद्धचित्तः सदा मोक्षमार्गे नितान्तं प्रवृत्तः प्रसादात् सशास्तुर्भवे ज्ञानयुक्तः स जीवन्मृतो वा भवेन्नित्यमुक्तः इति श्रीपरमार्थानन्दविरचितं श्रीदयानन्दपञ्चकं समाप्तम्।